शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये ॐ विश्वं विष्णुर्वषर्कारो भोदभव्यभवत्प्रभुः भोधकृद्भूतभृद्भावो भोदा भोदात्मा भूतभावनः भोदा पूदात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम्नेतं प्रधानपुरुषेश्वरः नारसिंहवपुश्रीवान् केशवपुरुषोत्तमः सर्वशर्वशिवस्थानम् भूदा दुर्निधिरव्ययः सम्भवो भावनो भर्त प्रभव प्रभुरीश्वरः स्वयम्भो शम्भुरादित्य पुष्कराक्षो महासुनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेशपद्मनाभूमरप्रभुहि विश्वकर्मा मनस्त्वष्टस्तविष्टस्तविनो ध्रुवः अग्राह्यशाश्वतकृष्णो प्रदर्धनः प्रभूतस्त्रिकबुब्धाम पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वि मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ सुरेश शरणं शर्म विश्वरेद प्रजाभव अह संवत्सरो व्याळ प्रत्यय सर्वदर्शनः ह च सर्वेश्वरसिद्ध सिद्धिसर्वादिरच्युतः मृषभीरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमनासत्य समात्मा संविधासमख अमोघ पुण्ठरीकाक्षो वृषकर्म ृशाकृतिः रुद्रो बहुशिरा बभ्रु विश्वयोनिशुचिश्रवः अमृतशाश्वतस्ताणो वरारोहो महातपः सर्वग सर्वविद्भालो विश्वत्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाको वेदवित् कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्षकृता कृदः चतुरात्मा चतुर्व्यूखश्चतुर्दंष्टचतुर्भुजः प्राजिष्णुर्भोजनं भोक्त सहिष्णु जगदा द्विजः अनघोऽपिजयोजेदा विश्वयोनि पुनर्वसुही उपेन्द्रो वामनप्रांशु अमोघशुचिरोज्जिरः अदीन्द्रसंग्रहसर्गो नियमो यमः वेद्यो वैद्यसदायो मी वीरः माधवो मधुः अदीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युदिः अनिर्देश्य वपु श्रीमान् अमेयात्महादृदृक् महेश्वासो महीभर्त श्रीनिवास सदा गतिः सुरानन्दो गोविन्दो गोविदाम्पदिः मरीच्युर्धमनोऽहंस सुपर्णो भुजगोत्तमः हिरण्यनाभुतभा पद्मनाभप्रजापतिः अमृत्यो सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणशास्ता विश्रुदात्मा िः गुरुर्गुरुतमो धाम सत्य सत्यपराक्रमः निमिषो निमिषश्रयि वाचस्पदिरुदार अग्रणेर्ग्रामणी श्रीमान् न्यायोनेता समीरणः सहस्रमोद्धा विश्वात्मा सहस्रपात् आवर्तयो निवर्तात्म संवृद सम्भ्रमर्धनः अह सुप्रसाद वह्निरनिरो धरणिधरः सुप्रसादप्रसन्नात्मा विश्वदृग्विश्व साधु साधुर्जघन्यो नारायणो नरः असङ्ख्ययो सिद्धित सिद्धार्थसिद्धसङ्कल्पसिद्धितसिद्धिसाधनः वृषाही वृषभो वृषपर्व पृषोधरः वर्धरो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाक्मी महेन्द्रो वसुदो वसुही नैकरूपो बृहद्रूप शिविविष्टप्रकाशनः ओजस्तेजोद्युतिधर प्रकाशात्मप्रतापनः भास्कर मन्त्रश्चन्द्रांशुभास्करद्युतिः अमृतां शुल्भौ भानु शशबिन्दुसुरीश्वरः औषधं जगद सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवन पावनो नलः कामः कामकृत्कान्दा कामा कामप्रदप्रभुहि युगादिकृत्युगावर्तु नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टशिष्टेष्ट नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहु महीधरः प्राणदो वासवानुजः अपां निधिरतिष्ठान अप्रमत्त प्रतिष्ठितः स्कन्ध स्कन्धरो धुर्युवरदो वायुवाहनः वासुदेवो बृहद्भानुरातिदेव पुरन्दरः अशोकस्तारणस्तार शूरशौर्यनेश्वरः अनुकूलशतावर्त पद्मे पद्मनिभीक्षणः पद्मनाभोरबिन्ताक्ष पद्मगर्भशरीरभृत् महद्दिरुद्ध्यो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीम समयज्ञो हविर्हरिः सर्वलिक्षणनिक्षिण्यो लिक्ष्मीवान् समितिञ्जयः भिक्षयोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानुविदाशनः उद्भवक्षोभणो देव श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परद्धि परमस्पष्ट दुष्टपुष्टशुभेक्षणः रामो विरामो विरदो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणव ऋधुः हिरण्यगर्भशत्रुभ्यो व्याप्तो वायुरोदक्षजः ऋतुसुदर्शनकालः परिमीष्टि परिग्रहः उग्रसंवर्षरोदक्षो विश्रामो विश्वदक्षनाह विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशः महाभो महाधनः अनिर्विन्नस्तविष्टो भोर्धर्मयुगो महामघः नक्षत्रनेमर्नक्षत्रे क्षमक्षामसमेहनः यज्ञयज्ञो महेजश्च कृतुसत्र सदां विधिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृद सुखद सुखोष मनोहरो मनोहरोज्जितक्रोधो वीरबाहुर्विदारणः स्वापनस्वापशो व्यापी नैकात्मा नैकर्मकृत् नैका वल्सरो वल्सरो वल्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्म कृद्धर्मी सदसक्षरमक्षरम् अविज्ञातासहस्रांशु विधाता कृतलक्षणः गभस्तिनेमि सत्वस्त सिंहो बोधमहेश्वरः आदिदेवो महादेवो देवेशो देवभृगुरुही उत्तरो गोपदुर्गोक्ता ज्ञानगम्य पुरातनः शरीरभूतभृग्भोक्तो कवीन्द्रो भूरिदक्षिणः सोमपुमृतपः सोम पुरुजित्पुरुसत्तमः विनयोजयसत्यसन्धो दाशाख सात्वम्पदिः जीवो दा साक्षी मुकुन्दो मिदविक्रमः अम्भोनिधिरनन्दात्महोदतिशयोदरः अजो महाखस्वभाव्यो जितमित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मत्रिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपदिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्धकृ महापराहो गोविन्द सुषेण कनगाङ्गदे गुह्यो गभीरोगन गुप्तश्चक्रगधादरः वेदस्वाङ्गोज्जितकृष्णो दृढसङ्घर्षणोच्चुडः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगवानन्दीवनमालीहलायुधः आदित्यो ज्योतिरादित्य सहिष्णोर्गतिसत्तमः सुधन्वा खण्डपरशु धारुणो द्रविणप्रदः दिवस्पृक् सर्वदृव्यासो वाचस्पतिरयो निजः त्रिसाम सामगसाम नर्वाणं भेषजम्भिषत् संन्यासकृश्चमशन्दो निष्ठाशान्तिपरायणम् शुभाङ्गशान्दिसृष्टकुमुद कुवलेशयः गोहिदो प्रशभाक्षो, वृषप्रियः अनिवर्ति निवृत्तात्म संक्षिप्त क्षेमकृचिवः श्रीवल्सवक्ष श्रीवास श्रीपदि श्रीमदाम्बरः श्रीधश्रीश श्रीनिवास श्री श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्री श्रेयः श्रीमान्लोकत्रयाश्रयः स्वाक्षस्वाङ्कसदानन्दो न दुर्ज्योतिर्गणेश्वरः विजिदात्मा विधेयात्मा सत्कीर्तिच्छिन्नसंशयः उदीर्न सर्वतश्चुक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूत विशोकशोकनाशनः अर्चुष्मानर्चितकुम्भो विशुद्धात्म विशोधनः अनिरुद्धो प्रतिरध प्रत्युग्नोमिदविक्रमः कालनेमि निहावीर शूरजनेश्वरः त्रिलोकात्म त्रिलोकेश केशव केशः हरिः कामदेव कामपाल कामीकान्तकृदागमः अनर्देशवपुर्विष्णुवीरोऽनन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मप्रब्राह्मणो ब्रह्म ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महाते च महोरगः महाक्रतुर् महायज्ञ महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोदहरणप्रियः पुरोहिता पुण्यपुण्यकीर्तननामयः मनोजवस्तीर्थकरो वसुरेध वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहवी सद्गति सत्ता सद्भूति सत्परायणः शुरसेनो यदुश्रेष्ठ संनिवास सुयामुनः भूतवासो वासुदेव वासु सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो दपराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति शदा शदानः एको नैकसभकाकी यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवल्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी ीरः विषमशून्यो कृदाशीलचलश्चलः अमानि मानधोमान्यो लोकस्वामी त्रिलोकधृ सुमेधा मेधजो धन्य सत्यमेधा धराधरः तेजो वृषो द्युधिधर सर्वशास्त्रपृदाम्बरः प्रग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यो चतुर्गधिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्को लोकसारङ्गसुतन्धुस्तन्धुवर्धनः इन्द्रकर्म महाकर्म कृतकर्म कृदागमः कृदा कृदा उल्भवः रत्ननाभ सुलोचनः अर्को वाचन शृङ्गि जयन्त सर्वविज्ञयी सर्ववागीश्वरेश्वरः महाकृतो महागर्तो महाभूतो महानिधिः कुमुदकुन्दर कुन्द पर्जन्यपवनोनिलः अमृतांशो अमृतवपु सर्वज्ञ सर्वतोमुखः सुलभ सुह्रदसिद्धशत्रुचिशत्रुतापनः ो दुम्भलोश्चाणोर्यान्ध्रनिषोदनः सहस्रार्चि सप्तजिह्व सप्तैद सप्तवाहनः अमूर्तिरलखोचिन्ध्यो भयकृभयनाशनः अणो बृहत्कृशस्तो गुणभृन्यर्गुणो महान् अदृदस्वदृदस्वास्य प्रांशो वंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामदः आश्रम श्रवणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिदा अपराजित सर्वसभो नियन्ता नियमो यमः सत्त्ववान्सात्विः सत्य सत्यधर्मपरायणः अभिप्रायप्रियाहोः प्रियकृत्प्रीतिवर्धनः विहाय सविधुर्ज्योति सुरुचिर्हुदु सूर्य त्रिदिर्विलोचनासूर्य सविधारिविलोचनः नन्दो हुदभुभोक्तसुखतो न्यैगजोग्रजः अनिर्विन्ना सदा मर्षि लोकाधिष्ठानमद्भुतं सनाल्सनातनतमकपिलकपिलप्रयः स्वस्तिदः स्वस्ति कृस्ति स्वस्ति स्वस्ति दक्षिणः हरौद्र कुण्डलीचक्रीविक्रमयोचितशासनः शताधिकशब्दसः शिशिरशर्वरीकरः अक्रोरपेशलो दक्षो दक्षिणक्षविणाम्बरः विद्वत्तमो पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्योदु स्वप्ननाशरः वीरारक्षणः सन्तु जीवनपर्यवस्थितः अनन्तरूपो अनन्तशेर्जितमन्योर्भयाभवः चतुराश्रो विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्माधिर्भीमो भीमपराक्रमः आधारनिलयो पुष्पहास प्रजागरः प्राणद प्राणदप्रणवपणः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविवेकात्म जन्ममृत्युजराधिका भूर्भुवः स्वस्तरुस्तारसविधा प्रविधामहः यज्ञो यज्ञो यज्ञोपतिर्यज्ञयज्ञाङ्गो यज्ञवाहनः यज्ञकृत्यज्ञकृत्यज्ञे यज्ञपुजज्ञसाधनः जादो एव च आत्मयो निःस्वयं जातो वैखानसामगायनः देवगीनन्दनसृष्ट श्रुधीश पापनाशनः शङ्खभिकी चक्रे शार्गधन्वगधाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः